ॐ वराहवदनाय नमः ॐ वराहै्याय नमः ॐ वररूपिण्यै नमः ॐ क्रोढाणाय नमः ॐ कोलामुखय नमः ॐ जगदाम्भाय नमः ॐ तारु श्वेश्वर्याय नमः ॐ शङ्खिन्यै नमः ॐ चक्रिण्यै नमः ॐ कट्कशूलगदास्ताय नमः ॐ मुसलधारिण्यै नमः ॐ हासखालिसमायक्ताय नमः ॐ भक्तार अभयप्रदायै नमः ॐ इष्टार्धायिण नमः ॐ गौराय नमः ॐ महागौराय नमः श्वर्याय नमः ॐ अंदे अम्दिन्याय नमः ॐ रुन्दे रुन्दिन्याय नमः ॐ जम्बे जम्बिन्याय नमः ॐ मोहे मोहिन्याय नमः ॐ स्तम्भे स्तम्भिन्याय नमः देवेशाय नमः ॐ शत्रुनाशिन्यै नमः ना ॐ अष्टभुजायै नमः ॐ चतुर्वस्ताय नमः ॐ सिंहारूढाय नमः ॐ त्रिलोचनायै नमः ॐ श्यामलाय नमः ॐ परामाय नमः ॐ ईशान्यायै निभाय नमः ॐ गणास्तन गणास्तनमोपेताय नमः ॐ कपिलाय नमः ॐ कलात्मिकायै नमः ॐ अभिखाय नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोपद्रवरा सगुणायै नमः ॐ निश्चलायै नमः ॐ विद्यायै नमः ॐ नित्यायै नमः ॐ नमः ॐ मारूप य नमः ॐ विश्वव्याप्तिन्यै नमः ॐ देव्यै नमः ॐ पशूनाम् अभयङ्कार्यै नमः ॐ कालिकायै नमः नागाय नमः ना ॐ परमेश्वरवल्लभाय नमः ॐ सुधायाय नमः ॐ स्तुत्यायै नमः ॐ सुरेशान्याय नमः अभयप्रधाय नमः ॐ वराहदेहसम्मुदाय नमः ॐ द्रोणीवरालसै नमः ॐ क्रोधिन्यायै नमः ॐ नीलस्याय नमः ॐ शुभाधाय नमः ॐ अशुभवारिण्यै नमः ॐ शत्रूणां वाग्स्तम्भनकारिण्यै नमः ॐ शत्रूणां गतिस्तम्भकारिण्यै नमः ॐ शत्रूणां मतिस्तम्भनकारिण्यै नमः ॐ शत्रूणामक्षस्तम्भनकारिण्ये नमः ॐ शत्रूणां मुखस्तम्भिन्यै नमः ॐ जिह्िन्यै नमः ॐ शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्ट सुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयं कार्यै नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्येशनकारिण्यै नमः ॐ वैर नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्याय नमः ॐ पीठात्मिकाय नमः ॐ देवदेव्यै नमः ॐ श्रेयस्मार्यायै नमः ॐ चिन्तितार्थप्रधाय लक्ष्मीविनाशिन्यै नमः ॐ सप्रप्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बहुवाराह्याय नमः ॐ स्वप्नवाराह्याय नमः ॐ भगवत्याय नमः ॐ ॐर्याय नमः ॐ ्यायै नमः ॐ सर्वमायायै नमः ॐ सर्वलोकात्मिकाय नमः ॐ महिषानासिनायै नमः ॐ बृहद्वाराह्याय नमः इति श्री महावाराहि अष्टोत्तरशतनामावली सम्पूर्णम्